श्री गुरुभ्यो नमः अ गजानन पद्मार्कम गजानन महनिशं अनेक तंतं भक्तानां तं एक तंतं उपासनके श्री महागणपतये नमः पुरवे सर्व लोकानां विषजेपवरोगिनां नितये सर्व विद्यानां नमः अस्मत गुरु चरणारविंदाभ्यां नमः पीताम्बरं करविराजितसङ्गचक्रं कौ कौमोदकी सरसिचं करुणाचमुत्रं राधासखायम् अधिसुन्दरमन्दहासं वातालयेशं प्रति भावयामि श्रीहरये नमः दशकं नापति एण्डकिणीं मात मातरं समुपसेदिवान् भवान्

वयंगुलो नमकिलं किलक्षत विस्मितोस्मित सखी जनेक्षिताम स्विन्न सन्न वपुषं निरीक्षिताम नित्य मुक्त वपुरव्ययो हरे बंदमेव कृपयान् मन्यता स्थीयतां चिरमुलु कले कलेति आगता भवनमेव सा प्राकुला प्राकुलु कलक्लपिलांदरे तदा सर्विरर्पितम्

मातरम् समुपसेदिवान् भवान् स्तन्यलोलपतयान्निवारयन् अङ्गमेत्यभविवान् वयोतरौ अर्थपीतकुचकुत्मले त्वयि स्निग्धः स मधुरान् नाम्बुजे दुःखमेषतः तर्तुमाशु जननी सामि पीदरसभङ्गसङ्कतक्रोधपारपरिपूत चेदसा मन्दतण्डमुपगृह्य पाठितम् मन्द त्वया उच्चलत्वनीतमुच्चकैस्तता जननी समातृता त्वत्यशोभिसरवत्तदर्शसा सत्य एव तदि विश्रुतं क्षितौ भेदमार्क परिमार्कितं वृषा त्वामवीक्ष्य परिमार्क यन्दयसौ सन्ददर्श सुकृतिन्यूलुखले मनीतमोतवे त्वां प्रभुपृष्य पतपीतभावना बासुरानन सरोजमाशुसा रोषरूषितमुखी सुखी पुरो वन्दनाय रसनामुपातते बन्धुमिच्छति यमेव सज्जनस्तम् भवन्तमयि बन्धुमिच्छति सा नियुज्य रशनागुणान् बहुन् त्वय्यङ्कुलोन्नमखिलं किलैक्षत विस्मितोत्स्मितसखीजनेक्षितां स्विन्न सन्नवभूषं निरीक्ष्यताम् नित्यमुत्तवभुरप्य अहोर बन्धमेव कृपयान्वन्यताः स्थीयतां चिरमूले कले कले आकता भवनमेव सायता प्राकुलु कलबिलान्तरे तथा सर्पितम् अदन्न यत्यपाश वा यत्यपाशसुखमो विभो वा भवान् एवमातिद्विजैरपि वा वातनात् परिपाहि मां गता नारायण ना किल गुरु भगवन् नमस्ते सर्वत्र गोविन्द रामसङ्कीर्तनं गोविन्दा गोविन्द रमा रमण गोविन्द गोविन्द श्रीकृष्णार्पण